अथ श्रीमहामृत्युञ्जयकवचम्। भैरवुवाच शृणु स्वपरमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। त्रैलोक्याधिपति भूत्वा सुखितोऽस्मि महेश्वरी। यं धृत्वा य पठित्वा च यं श्रुत्वा कवचोत्तमं तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरव ऋषिः, गायत्री छन्दः, श्रीमृत्युञ्जय रुद्रो देवता। ॐ बीजं, जुं शक्तिः, सह कीलकं, हौं इति तत्त्वं। चतुर्वर्गफलसाधने पाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते तत्रस्थं चिन्तये साध्यं मृत्युं प्राप्नोति जीवति। ॐ जुः स हौं शिरः पातु देवमृत्युञ्जयो मम। श्रीशिवो वै ललाटं च ॐ हौं भ्रुवो सदाशिवः। नीलकण्ठोऽवता नेत्रे कपर्दिमेवताच्छ्रुति। त्रिलोचनोऽवतां गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदो अष्टौ मे कृतिकाम्बरः। हनु मे हाटकेशानो मुखं वटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। अस्तनो तारापतिः पातु वक्षः पशुपति मम। कुक्षिं कुबेरवदनः पार्श्वौ मे मारसासनः। सर्वं पातु तथा नाभिं शूलिपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दुरुमेधकघातकः। जागरूकोऽवता जानु जङ्घे मे कालभैरवः। गुल्फौ पाया जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं सद्धो जातु ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलबीकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्ममः। ऐशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः। नैऋत्यां शम्भुरव्यानमां वायव्यां वायुवाहनः। उधर्वं बलप्रमथनः पाताले परमेश्वरः। दक्षदिशु दास पातु महामृत्युञ्जयश्च मां। रणे राजकुले धुते विषमे प्राणसंशये। पायादोजुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायां सर्वेश्वरः पातु निशाम्यां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः। सर्वदा सर्वतः पातु ॐ जुं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं। य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्धुद्धं हत्वा शत्रुजयं लभेत्। जपं कृत्वा गहे देवी सम्प्राप्स्यति सुखं पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत कवचमादरात्। भैरव उवाच शृणु स्वपरमेशानि कवचं मन्मुखोदितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। त्रैलोक्याधिपति भूत्वा सुखितोऽस्मि महेश्वरी। यं धृत्वा य पठित्वा च यं श्रुत्वा कवचोत्तमं। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जय कवचस्य श्रीभैरव ऋषिः गायत्री छन्दः श्रीमृत्युञ्जय रुद्रो देवता। ॐ बीजं जुं शक्तिः सह कीलकं हौं इति तत्त्वं। चतुर्वर्गफलसाधने पाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते तत्रस्थं चिन्तये साध्यं मृत्युं प्राप्नोति जीवति। ॐ जुः स हौं शिरः पातु देवमृत्युञ्जयो मम। श्रीशिवो वै ललाटं च ॐ हौं भ्रुवो सदाशिवः। नीलकण्ठोऽवता नेत्रे कपर्दिमेवताच्छ्रुति। त्रिलोचनोऽवतां गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटव्रीदो अष्टौ मे कृतिकाम्बरः। हनु मे हाटकेशाणो मुखं वटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। अस्तनो तारापतिः पातु वक्षः पशुपति मम। कुक्षिं कुबेरवदनः पार्श्वौ मे मारसासनः। सर्वं पातु तथा नाभिं शूलिपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दुरुमेधकघातकः। जागरूकोऽवता जानु जङ्घे मे कालभैरवः। गुल्फौ पाया जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं सद्धो जातु ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलबीकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्ममः। ऐशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः। नैऋत्यां शम्भुरव्यानमां वायव्यां वायुवाहनः। उधर्वं बलप्रमथनः पाताले परमेश्वरः। दक्षदिशु दास पातु महामृत्युञ्जयश्च मां। रणे राजकुले धुते विषमे प्राणसंशये। पायादोजुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायां सर्वेश्वरः पातु निशाम्यां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः। सर्वदा सर्वतः पातु ॐ जुं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं। य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्धुद्धं हत्वा शत्रुजयं लभेत्। जपं कृत्वा गहे देवी सम्प्राप्स्यति सुखं पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत कवचमादरात्। भैरवुवाच शृणु स्वपरमेशानि कवचं मन्मुखोदितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। त्रैलोक्याधिपति भूत्वा सुखितोऽस्मि महेश्वरी। यं धृत्वा य पठित्वा च यं श्रुत्वा कवचोत्तमं। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जय कवचस्य श्रीभैरव ऋषिः गायत्री छन्दः श्रीमृत्युञ्जय रुद्रो देवता। ॐ बीजं जुं शक्तिः सह कीलकं हौं इति तत्त्वं। चतुर्वर्गफलसाधने पाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते। तत्रस्थं चिन्तये साध्यं मृत्युं प्राप्नोति जीवति। ॐ जुः स हौं शिरः पातु देवमृत्युञ्जयो मम। श्रीशिवो वै ललाटं च ॐ हौं भ्रुवो सदाशिवः। नीलकण्ठोऽवता नेत्रे कपर्दिमेवताच्छ्रुति। त्रिलोचनोऽवतां गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटव्रीदो अष्टौ मे कृतिकाम्बरः। हनु मे हाटकेशानो मुखं वटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादं गुलिसंयुतान्। अस्तनो तारापतिः पातु वक्षः पशुपति मम। कुक्षिं कुबेरवदनः पार्श्वौ मे मारसासनः। सर्वं पातु तथा नाभिं शूलिपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दुरुमेधकघातकः। जागरूको वताज्जानु जङ्घे मे कालभैरवः। गुल्फौ पाया जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं सद्धो जातु ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलबीकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्ममः। ऐशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः। नैऋत्यां शम्भुरव्यानमां वायव्यां वायुवाहनः। उधर्वं बलप्रमथनः पाताले परमेश्वरः। दक्षदिशु दास पातु महामृत्युञ्जयश्च मां। रणे राजकुले धुते विषमे प्राणसंशये। पायादोजुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायां सर्वेश्वरः पातु निशाम्यां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः। सर्वदा सर्वतः पातु ॐ जुं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं। य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्धुद्धं हत्वा शत्रुजयं लभेत्। जपं कृत्वा गहे देवी सम्प्राप्स्यति सुखं पुनः। महाभये महारोगे महामारी भये तथा। दुर्भिक्षे शत्रुसंहारे पठेत कवचमादरात्। भैरवुवाच शृणु स्वपरमेशानि कवचं मन्मुखोदितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। त्रैलोक्याधिपति भूत्वा सुखितोऽस्मि महेश्वरी। यं धृत्वा य पठित्वा च यं श्रुत्वा कवचोत्तमं। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जय कवचस्य श्रीभैरव ऋषिः गायत्री छन्दः श्रीमृत्युञ्जय रुद्रो देवता। ॐ बीजं जुं शक्तिः सह कीलकं हौं इति तत्त्वं। चतुर्वर्गफलसाधने पाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते। तत्रस्थं चिन्तये साध्यं मृत्युं प्राप्नोति जीवति। ॐ जुः स हौं शिरः पातु देवमृत्युञ्जयो मम। श्रीशिवो वै ललाटं च ॐ हौं भ्रुवो सदाशिवः। नीलकण्ठोऽवता नेत्रे कपर्दिमेवताच्छ्रुति। त्रिलोचनोऽवतां गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटव्रीदो अष्टौ मे कृतिकाम्बरः। हनु मे हाटकेशाणो मुखं वटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। अस्तनो तारापतिः पातु वक्षः पशुपति मम। कुक्षिं कुबेरवदनः पार्श्वौ मे मारसासनः। सर्वं पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया। दुरुमेधकघातकः। जागरूको वताज्जानु जङ्घे मे कालभैरवः। गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं सद्धो जातु ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलबीकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्ममः। ऐशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः। नैऋत्यां शम्भुरव्यानमां वायव्यां वायुवाहनः। उधर्वं बलप्रमथनः पाताले परमेश्वरः। दक्षदिशु दास पातु महामृत्युञ्जयश्च मां। रणे राजकुले धुते विषमे प्राणसंशये। पायादोजुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायां सर्वेश्वरः पातु निशाम्यां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः। सर्वदा सर्वतः पातु ॐ जुं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं। य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्धुद्धं हत्वा शत्रुजयं लभेत्। जपं कृत्वा गहे देवी सम्प्राप्स्यति सुखं पुनः। महाभये महारोगे महामारी भये तथा। दुर्भिक्षे शत्रुसंहारे पठेत कवचमादरात्। भैरव उवाच शृणु स्वपरमेशानि कवचं मन्मुखोदितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। त्रैलोक्याधिपति भूत्वा सुखितोऽस्मि महेश्वरी। यं धृत्वा य पठित्वा च यं श्रुत्वा कवचोत्तमं। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जय कवचस्य श्रीभैरव ऋषिः गायत्री छन्दः श्रीमृत्युञ्जय रुद्रो देवता। ॐ बीजं जुं शक्तिः सह कीलकं हौं इति तत्त्वं। चतुर्वर्गफलसाधने पाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते। तत्रस्थं चिन्तये साध्यं मृत्युं प्राप्नोति जीवति। ॐ जुः स हौं शिरः पातु देवमृत्युञ्जयो मम। श्रीशिवो वै ललाटं च ॐ हौं भ्रुवो सदाशिवः। नीलकण्ठोऽवता नेत्रे कपर्दिमेवताच्छ्रुति। त्रिलोचनोऽवतां गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदो अष्टौ मे कृतिकाम्बरः। हनु मे हाटकेशाणो मुखं वटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् अस्तनो तारापतिः पातु वक्षः पशुपति मम कुक्षिं कुबेरवदनः पार्श्वो मे मारशासनः सर्वं पातु तथा नाभिं शूलिपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेधकघातकः जागरूको वताज्जानु जङ्घे मे कालभैरवः गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं सद्धो जातु ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलबीकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्ममः ऐशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यानमां वायव्यां वायुवाहनः उधर्वं बलप्रमथनः पाताले परमेश्वरः दक्षदिशु दास पातु महामृत्युञ्जयश्च मां रणे राजकुले धुते विषमे प्राणसंशये पायादोजुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायां सर्वेश्वरः पातु निशाम्यां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोदयः सर्वदा सर्वतः पातु ॐ जुं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्धुद्धं हत्वा शत्रुजयं लभेत् जपं कृत्वा गहे देवी सम्प्राप्स्यति सुखं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत कवचमादरात्। भैरवुवाच शृणु स्वपरमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं त्रैलोक्याधिपति भूत्वा सुखितोऽस्मि महेश्वरी यं धृत्वा य पठित्वा च यं श्रुत्वा कवचोत्तमं तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जय कवचस्य श्रीभैरव ऋषिः गायत्री छन्दः श्रीमृत्युञ्जय रुद्रो देवता ॐ बीजं जुं शक्तिः सह कीलकं हौं इति तत्त्वं चतुर्वर्गफलसाधने पाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते तत्रस्थं चिन्तये साध्यं मृत्युं प्राप्नोति जीवति। ॐ जुः स हौं शिरः पातु। देवो मृत्युञ्जयो मम। श्रीशिवो वै ललाटं च ॐ हौं भ्रुवो सदाशिवः। नीलकण्ठोऽवता नेत्रे कपर्दिमेवताच्छ्रुति। त्रिलोचनोऽवतां गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटव्रीदो अष्टौ मे कृतिकाम्बरः। हनु मे हाटकेशानो मुखं वटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। अस्तनो तारापतिः पातु वक्षः पशुपति मम। कुक्षिं कुबेरवदनः पार्श्वौ मे मारसासनः। सर्वं पातु तथा नाभिं शूलिपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दुरुमेधकघातकः। जागरूकोऽवता जानु जङ्घे मे कालभैरवः। गुल्फौ पाया जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं सद्धो जातु ममावतु। रक्षाहीनं नामहीनं वपुः पातु अमृतेश्वरः। पूर्वे बलबीकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्ममः। ऐशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः। नैऋत्यां शम्भुरव्यानमां वायव्यां वायुवाहनः। उधर्वं बलप्रमथनः पाताले परमेश्वरः। दक्षदिशु दास पातु महामृत्युञ्जयश्च मां। रणे राजकुले धुते विषमे प्राणसंशये। पायादोजुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायां सर्वेश्वरः पातु निशाम्यां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः। सर्वदा सर्वतः पातु ॐ जुं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं। य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्धुद्धं हत्वा शत्रुजयं लभेत्। जपं कृत्वा गहे देवी सम्प्राप्स्यति सुखं पुनः। महाभये महारोगे महामारी भये तथा। दुर्भिक्षे शत्रुसंहारे पठेत कवचमादरात्। भैरव उवाच शृणु स्वपरमेशानि कवचं मन्मुखोदितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। त्रैलोक्याधिपति भूत्वा सुखितोऽस्मि महेश्वरी। यं धृत्वा य पठित्वा च यं श्रुत्वा कवचोत्तमं। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः। ॐ। अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्रीमृत्युञ्जय रुद्रो देवता ॐ बीजं जुं शक्तिः सह कीलकं हौं इति तत्त्वं चतुर्वर्गफलसाधने पाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते तत्रस्थं चिन्तये साध्यं मृत्युं प्राप्नोति जीवति। ॐ जुः स हौं शिरः पातु देव मृत्युञ्जयो मम श्रीशिवो वै ललाटं च ॐ हौं भ्रुवो सदाशिवः नीलकण्ठोऽवता नेत्रे कपर्दिमेवताच्छ्रुति त्रिलोचनोऽवतां गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटव्रीदो अष्टौ मे कृतिकाम्बरः हनु मे हाटकेशानो मुखं वटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् अस्तनो तारापतिः पातु वक्षः पशुपति मम कुक्षिं कुबेरवदनः पार्श्वो मे मारशासनः सर्वं पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेधकघातकः जागरूको वताज्जानु जङ्घे मे कालभैरवः गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं सद्धो जातु ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलबीकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्ममः ऐशान्यामीश्वरः पायात् आग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यानमां वायव्यां वायुवाहनः उधर्वं बलप्रमथनः पाताले परमेश्वरः दक्षदिशु दास पातु महामृत्युञ्जयश्च मां रणे राजकुले धुते विषमे प्राणसंशये पायादोजुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायां सर्वेश्वरः पातु निशाम्यां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोदयः सर्वदा सर्वतः पातु ॐ जुं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्धुद्धं हत्वा शत्रुजयं लभेत् जपं कृत्वा गहे देवी सम्प्राप्स्यति सुखं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत कवचमादरात्। इति महामृत्युञ्जय कवचं सम्पूर्णम्।